श्रीगणेशाय नमः। श्रीशुक्राष्टोत्तरशतनामस्तोत्रम् बीजमन्त्रः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। शुक्रः शुचिः शुभगुणः शुभदः शुभलक्षणः शोभनाभः शुभ्ररूपः शुद्धः स्फटिकभास्वरः दीनार्तिहारको दैत्य गुरुः देवाभिवन्दितः काव्यासक्तः कामपालः कविः कल्याणदायकः भद्रमूर्तिर्भद्रगुणो भार्गवो भक्तपालनः भोगदो भुवनाध्यक्षो भुक्तिमुक्तिफलप्रदः चारुशीलश्चारुरूपश्चारुचन्द्रनिभाननः निधिर्निखिलशास्त्रज्ञो नीतिविद्याधुरन्धरः सर्वलक्षणसम्पन्नः सर्वापद्गुणवर्जितः समानाधिकनिर्मुक्तः सकलागमपारगः भृगुर्भोगकरो भूमि सुरपालनतत्परः मनस्वी मानदो मान्यो मायातीतो महाशयः बलिप्रसन्नो भयदो बलिबलपराक्रमः भवपाशपरित्यागो बलिबन्धविमोचकः घनाशयो घनाध्यक्षो कम्बुग्रीवः कलाधरः कारुण्यरससम्पूर्णः कल्याणगुणवर्धनः श्वेताम्बरः श्वेतवपुः चतुर्भुजसमन्वितः अक्षमालाधरो चिन्त्यः अक्षीणगुणभासुरः नक्षत्रगणसञ्चारो नयदो नीतिमार्गदः वर्षप्रदो ऋषिकेशः क्लेशनाशकरः कविः चिन्तितार्थप्रदः शान्तः मतिः चित्तसमाधिकृत् आदिव्याधिहरो भूरि विक्रमः पुण्यदायकः पुराणपुरुषः पूज्य पुरुहूतादिसन्नुतः अजेयो विजितारातिर्विविधाभरणोज्ज्वलः कुन्दपुष्पप्रतीकासो मन्दहासो महामतिः मुक्ताफलसमानाभो मुक्तिदो मुनिसन्नुतः रत्नसिंहासनारूढो रथस्थो रजतप्रभः सूर्यप्राग्देशसञ्चारः शूरशत्रुसुहृत्कविः तुलावृषभराशीसो दुर्धरो धर्मपालकः भाग्यदो भव्यचारित्रो भवपाशविमोचकः गौळदेशेश्वरो गोप्ता गुणी गुणविभूषणः ज्येष्ठा नक्षत्रसम्भूतो ज्येष्ठः श्रेष्ठः शुचिस्मितः अपर्वर्गप्रदोऽनन्ता सन्तानफलदायकः सर्वैश्वर्यप्रदः सर्व गीर्वाणगणसन्नुतः एवं शुक्रगृहस्यैव क्रमादष्टोत्तरं शतं सर्वपापप्रशमनं सर्वपुण्यफलप्रदम् यः पठेत् शृणुयाद्वापि सर्वान् कामानमाप्नुयात्। शुक्रः शुचिः शुभगुणः शुभदः शुभलक्षणः शोभनाभः शुभ्ररूपः शुद्धः स्फटिकभास्वरः दीनार्तिहारको दैत्य गुरुः देवाभिवन्दितः काव्यासक्तः कामपालः कविः कल्याणदायकः भद्रमूर्तिर्भद्रगुणो
भार्गवो भक्तपालनः भोगदो भुवनाध्यक्षो भुक्तिमुक्तिफलप्रदः चारुशीलश्चारुरूपश्चारुचन्द्रनिभाननः निधिर्निखिलशास्त्रज्ञो नीतिविद्याधुरन्धरः सर्वलक्षणसम्पन्नः सर्वापद्गुणवर्जितः समानाधिकनिर्मुक्तः सकलागमपारगः भृगुर्भोगकरो भूमि सुरपालनतत्परः मनस्वी मानदो मान्यो मायातीतो महाशयः बलिप्रसन्नो भयदो बलीबलपराक्रमः भवपाशपरित्यागो बलिबन्धविमोचकः घनाशयो घनाध्यक्षो कम्बुग्रीवः कलाधरः कारुण्यरससम्पूर्णः कल्याणगुणवर्धनः श्वेताम्बरः श्वेतवपुः चतुर्भुजसमन्वितः अक्षमालाधरो चिन्त्यः अक्षीणगुणभासुरः नक्षत्रगणसञ्चारो नयदो नीतिमार्गदः वर्षप्रदो ऋषिकेशः क्लेशनाशकरः कविः चिन्तितार्थप्रदः शान्तः मतिः चित्तसमाधिकृत् आदिव्याधिहरो भूरि विक्रमः पुण्यदायकः पुराणपुरुषः पूज्य पुरुहूतादिसन्नुतः अजेयो विजितारातिर्विविधाभरणोज्ज्वलः कुन्दपुष्पप्रतीकासो मन्दहासो महामतिः मुक्ताफलसमानाभो मुक्तिदो मुनिसन्नुतः रत्नसिंहासनारूढो रथस्थो रजतप्रभः सूर्यप्राग्देशसञ्चारः शूरशत्रुसुहृत्कविः तुलावृषभराशीसो दुर्धरो धर्मपालकः भाग्यदो भव्यचारित्रो भवपाशविमोचकः गौळदेशेश्वरो गोप्ता गुणी गुणविभूषणः ज्येष्ठा नक्षत्रशम्भूतो ज्येष्ठः श्रेष्ठः शुचिस्मितः अपर्वर्गप्रदोऽनन्ता सन्तानफलदायकः सर्वैश्वर्यप्रदः सर्व गीर्वाणगणसन्नुतः एवं शुक्रगृहस्यैव क्रमादष्टोत्तरं शतम् सर्वपापप्रशमनं सर्वपुण्यफलप्रदम् यः पठेत् शृणुयाद्वापि सर्वान् कामानमाप्नुयात् शुक्रः शुचिः शुभगुणः सुभदः शुभलक्षणः शोभनाभः शुभ्ररूपः शुद्धः स्फटिकभास्वरः दीनार्तिहारको दैत्य गुरुः देवाभिवन्दितः काव्यासक्तः कामपालः कविः कल्याणदायकः भद्रमूर्तिर्भद्रगुणो भार्गवो भक्तपालनः भोगदो भुवनाध्यक्षो भुक्तिमुक्तिफलप्रदः चारुशीलश्चारुरूपश्चारुचन्द्रनिभाननः निधिर्निखिलशास्त्रज्ञो नीतिविद्याधुरन्धरः सर्वलक्षणसम्पन्नः सर्वापद्गुणवर्जितः समानाधिकनिर्मुक्तः सकलागमपारगः भृगुर्भोगकरो भूमि सुरपालनतत्परः मनस्वी मानदो मान्यो मायातीतो महाशयः
बलिप्रसन्नो भयदो बलीबलपराक्रमः भवपाशपरित्यागो बलिबन्धविमोचकः घनाशयो घनाध्यक्षो कम्बुग्रीवः कलाधरः कारुण्यरससम्पूर्णः कल्याणगुणवर्धनः श्वेताम्बरः श्वेतवपुः चतुर्भुजसमन्वितः अक्षमालाधरो चिन्त्यः अक्षीणगुणभासुरः नक्षत्रगणसञ्चारो नयदो नीतिमार्गदः वर्षप्रदो ऋषिकेशः क्लेशनाशकरः कविः चिन्तितार्थप्रदः शान्तः मतिः चित्तसमाधिकृत् आदिव्याधिहरो भूरि विक्रमः पुण्यदायकः पुराणपुरुषः पूज्य पुरुहूतादिसन्नुतः अजेयो विजितारातिर्विविधाभरणोज्ज्वलः कुन्दपुष्पप्रतीकासो मन्दहासो महामतिः मुक्ताफलसमानाभो मुक्तिदो मुनिसन्नुतः रत्नसिंहासनारूढो रथस्थो रजतप्रभः सूर्यप्राग्देशसञ्चारः शूरशत्रुसुहृत्कविः तुलावृषभराशीसो दुर्धरो धर्मपालकः भाग्यदो भव्यचारित्रो भवपाशविमोचकः गौळदेशेश्वरो गोप्ता गुणी गुणविभूषणः ज्येष्ठा नक्षत्रशम्भूतो ज्येष्ठः श्रेष्ठः शुचिस्मितः अपर्वर्गप्रदोऽनन्ता सन्तानफलदायकः सर्वैश्वर्यप्रदः सर्व गीर्वाणगणसन्नुतः एवं शुक्रगृहस्यैव क्रमादष्टोत्तरं शतं सर्वपापप्रशमनं सर्वपुण्यफलप्रदम् यः पठेत् शृणुयाद्वापि सर्वान् कामान् माप्नुयात् शुक्रः शुचिः शुभगुणः सुभदः शुभलक्षणः शोभनाभः शुभ्ररूपः शुद्धस्फटिकभास्वरः दीनार्तिहारको दैत्य गुरुः देवाभिवन्दितः काव्यासक्तः कामपालः कविः कल्याणदायकः भद्रमूर्तिर्भद्रगुणो भार्गवो भक्तपालनः भोगदो भुवनाध्यक्षो भुक्तिमुक्तिफलप्रदः चारुशीलश्चारुरूपश्चारुचन्द्रनिभाननः निधिर्निखिलशास्त्रज्ञो नीतिविद्याधुरन्धरः सर्वलक्षणसम्पन्नः सर्वापद्गुणवर्जितः समानाधिकनिर्मुक्तः सकलागमपारगः भृगुर्भोगकरो भूमि सुरपालनतत्परः मनस्वी मानदो मान्यो मायातीतो महाशयः बलिप्रसन्नो भयदो बलीबलपराक्रमः भवपाशपरित्यागो बलिबन्धविमोचकः घनाशयो घनाध्यक्षो कम्बुग्रीवः कलाधरः कारुण्यरससम्पूर्णः कल्याणगुणवर्धनः श्वेताम्बरः श्वेतवपुः चतुर्भुजसमन्वितः अक्षमालाधरो चिन्त्यः अक्षीणगुणभासुरः नक्षत्रगणसञ्चारो नयदो नीतिमार्गदः वर्षप्रदो ऋषिकेशः क्लेशनाशकरः कविः
चिन्तितार्थप्रदः शान्त मतिः चित्तसमाधिकृत् आदिव्याधिहरो भूरि विक्रमः पुण्यदायकः पुराणपुरुषः पूज्य पुरुहूतादिसन्नुतः अजेयो विजितारातिर्विविधाभरणोज्ज्वलः कुन्दपुष्पप्रतीकासो मन्दहासो महामतिः मुक्ताफलसमानाभो मुक्तिदो मुनिसन्नुतः रत्नसिंहासनारूढो रथस्थो रजतप्रभः सूर्यप्राग्देशसञ्चारः शूरशत्रुसुहृत्कविः तुलावृषभराशीसो दुर्धरो धर्मपालकः भाग्यदो भव्यचारित्रो भवपाशविमोचकः गौळदेशेश्वरो गोप्ता गुणी गुणविभूषणः ज्येष्ठा नक्षत्रशम्भूतो ज्येष्ठः श्रेष्ठः शुचिस्मितः अपर्वर्गप्रदोऽनन्ता सन्तानफलदायकः सर्वैश्वर्यप्रदः सर्व गीर्वाणगणसन्नुतः एवं शुक्रगृहस्यैव क्रमादष्टोत्तरं शतम् सर्वपापप्रशमनं सर्वपुण्यफलप्रदम् यः पठेत् शृणुयाद्वापि सर्वान् कामान् माप्नुयात् शुक्रः शुचिः शुभगुणः सुभदः शुभलक्षणः शोभनाभः शुभ्ररूपः शुद्धस्फटिकभास्वरः दीनार्तिहारको दैत्य गुरुः देवाभिवन्दितः काव्यासक्तः कामपालः कविः कल्याणदायकः भद्रमूर्तिर्भद्रगुणो भार्गवो भक्तपालनः भोगदो भुवनाध्यक्षो भुक्तिमुक्तिफलप्रदः चारुशीलश्चारुरूपश्चारुचन्द्रनिभाननः निधिर्निखिलशास्त्रज्ञो नीतिविद्याधुरन्धरः सर्वलक्षणसम्पन्नः सर्वापद्गुणवर्जितः समानाधिकनिर्मुक्तः सकलागमपारगः भृगुर्भोगकरो भूमि सुरपालनतत्परः मनस्वी मानदो मान्यो मायातीतो महाशयः बलिप्रसन्नो भयदो बलीबलपराक्रमः भवपाशपरित्यागो बलिबन्धविमोचकः घनाशयो घनाध्यक्षो कम्बुग्रीवः कलाधरः कारुण्यरससम्पूर्णः कल्याणगुणवर्धनः श्वेताम्बरः श्वेतवपुः चतुर्भुजसमन्वितः अक्षमालाधरो चिन्त्यः अक्षीणगुणभासुरः नक्षत्रगणसञ्चारो नयदो नीतिमार्गदः वर्षप्रदो ऋषिकेशः क्लेशनाशकरः कविः चिन्तितार्थप्रदः शान्त मतिः चित्तसमाधिकृत् आदिव्याधिहरो भूरि विक्रमः पुण्यदायकः पुराणपुरुषः पूज्य पुरुहूतादिसन्नुतः अजेयो विजितारातिर्विविधाभरणोज्ज्वलः कुन्दपुष्पप्रतीकासो मन्दहासो महामतिः मुक्ताफलसमानाभो मुक्तिदो मुनिसन्नुतः रत्नसिंहासनारूढो रथस्थो रजतप्रभः सूर्यप्राग्देशसञ्चारः
सूरशत्रुसुहृत्कविः तुलावृषभराशीसो दुर्धरो धर्मपालकः भाग्यदो भव्यचारित्रो भवपाशविमोचकः गौळदेशेश्वरो गोप्ता गुणी गुणविभूषणः ज्येष्ठा नक्षत्रशम्भूतो ज्येष्ठः श्रेष्ठः शुचिस्मितः अपर्वर्गप्रदोऽनन्ता सन्तानफलदायकः सर्वैश्वर्यप्रदः सर्व गीर्वाणगणसन्नुतः एवं शुक्रगृहस्यैव क्रमादष्टोत्तरं शतम् सर्वपापप्रशमनं सर्वपुण्यफलप्रदम् यः पठेत् शृणुयाद्वापि सर्वान् कामानमाप्नुयात् शुक्रः शुचिः शुभगुणः सुभदः शुभलक्षणः शोभनाभः शुभ्ररूपः शुद्धः स्फटिकभास्वरः दीनार्तिहारको दैत्य गुरुः देवाभिवन्दितः काव्यासक्तः कामपालः कविः कल्याणदायकः भद्रमूर्तिर्भद्रगुणो भार्गवो भक्तपालनः भोगदो भुवनाध्यक्षो भुक्तिमुक्तिफलप्रदः चारुशीलश्चारुरूपश्चारुचन्द्रनिभाननः निधिर्निखिलशास्त्रज्ञो नीतिविद्याधुरन्धरः सर्वलक्षणसम्पन्नः सर्वापद्गुणवर्जितः समानाधिकनिर्मुक्तः सकलागमपारगः भृगुर्भोगकरो भूमि सुरपालनतत्परः मनस्वी मानदो मान्यो मायातीतो महाशयः बलिप्रसन्नो भयदो बलिबलपराक्रमः भवपाशपरित्यागो बलिबन्धविमोचकः घनाशयो घनाध्यक्षो कम्बुग्रीवः कलाधरः कारुण्यरससम्पूर्णः कल्याणगुणवर्धनः श्वेताम्बरः श्वेतवपुः चतुर्भुजसमन्वितः अक्षमालाधरो चिन्त्यः अक्षीणगुणभासुरः नक्षत्रगणसञ्चारो नयदो नीतिमार्गदः वर्षप्रदो ऋषिकेशः क्लेशनाशकरः कविः चिन्तितार्थप्रदः शान्तः मतिः चित्तसमाधिकृत् आदिव्याधिहरो भूरि विक्रमः पुण्यदायकः पुराणपुरुषः पूज्य पुरुहूतादिसन्नुतः अजेयो विजितारातिर्विविधाभरणोज्ज्वलः कुन्दपुष्पप्रतीकासो मन्दहासो महामतिः मुक्ताफलसमानाभो मुक्तिदो मुनिसन्नुतः रत्नसिंहासनारूढो रथस्थो रजतप्रभः सूर्यप्राग्देशसञ्चारः शूरशत्रुसुहृत्कविः तुलावृषभराशीसो दुर्धरो धर्मपालकः भाग्यदो भव्यचारित्रो भवपाशविमोचकः गौळदेशेश्वरो गोप्ता गुणी गुणविभूषणः ज्येष्ठा नक्षत्रशम्भूतो ज्येष्ठः श्रेष्ठः शुचिस्मितः अपर्वर्गप्रदोऽनन्ता सन्तानफलदायकः सर्वैश्वर्यप्रदः सर्व गीर्वाणगणसन्नुतः एवं शुक्रगृहस्यैव क्रमादष्टोत्तरं शतम्
सर्वपापप्रशमनं सर्वपुण्यफलप्रदम् यः पठेत् शृणुयाद्वापि सर्वान् कामानमाप्नुयात् शुक्रः शुचिः शुभगुणः सुभदः शुभलक्षणः शोभनाभः शुभ्ररूपः शुद्धः स्फटिकभास्वरः दीनार्तिहारको दैत्य गुरुः देवाभिवन्दितः काव्यासक्तः कामपालः कविः कल्याणदायकः भद्रमूर्तिर्भद्रगुणो भार्गवो भक्तपालनः भोगदो भुवनाध्यक्षो भुक्तिमुक्तिफलप्रदः चारुशीलश्चारुरूपश्चारुचन्द्रनिभाननः निधिर्निखिलशास्त्रज्ञो नीतिविद्याधुरन्धरः सर्वलक्षणसम्पन्नः सर्वापद्गुणवर्जितः समानाधिकनिर्मुक्तः सकलागमपारगः भृगुर्भोगकरो भूमि सुरपालनतत्परः मनस्वी मानदो मान्यो मायातीतो महाशयः बलिप्रसन्नो भयदो बलिबलपराक्रमः भवपाशपरित्यागो बलिबन्धविमोचकः घनाशयो घनाध्यक्षो कम्बुग्रीवः कलाधरः कारुण्यरससम्पूर्णः कल्याणगुणवर्धनः श्वेताम्बरः श्वेतवपुः चतुर्भुजसमन्वितः अक्षमालाधरो चिन्त्यः अक्षीणगुणभासुरः नक्षत्रगणसञ्चारो नयदो नीतिमार्गदः वर्षप्रदो ऋषिकेशः क्लेशनाशकरः कविः चिन्तितार्थप्रदः शान्तः मतिः चित्तसमाधिकृत् आदिव्याधिहरो भूरि विक्रमः पुण्यदायकः पुराणपुरुषः पूज्य पुरुहूतादिसन्नुतः अजेयो विजितारातिर्विविधाभरणोज्ज्वलः कुन्दपुष्पप्रतीकासो मन्दहासो महामतिः मुक्ताफलसमानाभो मुक्तिदो मुनिसन्नुतः रत्नसिंहासनारूढो रथस्थो रजतप्रभः सूर्यप्राग्देशसञ्चारः शूरशत्रुसुहृत्कविः तुलावृषभराशीसो दुर्धरो धर्मपालकः भाग्यदो भव्यचारित्रो भवपाशविमोचकः गौळदेशेश्वरो गोप्ता गुणी गुणविभूषणः ज्येष्ठा नक्षत्रशम्भूतो ज्येष्ठः श्रेष्ठः शुचिस्मितः अपर्वर्गप्रधोनन्ता सन्तानफलदायकः सर्वैश्वर्यप्रदः सर्व गीर्वाणगणसन्नुतः एवं शुक्रगृहस्यैव क्रमादष्टोत्तरं शतम् सर्वपापप्रशमनं सर्वपुण्यफलप्रदम् यः पठेत् शृणुयाद्वापि सर्वान् कामानमाप्नुयात्।